श्रीकृष्णावधूतपण्डितविरचिते श्रीराघवेन्द्रतन्त्रे प्रथमपटलम्। अथात श्रीराघवेन्द्रतन्त्रं वक्षे तवाज्ञया कृष्णावधूतनामाहं कलौ प्रत्यक्षसिद्धिदम्। नारायणं नमस्कृत्य रामकृष्णद्वयात्मकं मारुतित्रितयं प्राणं ततो ग्रन्थमुदीरये। श्रीराघवेन्द्रगुरुराट् सार्वभौमाङ्घ्रिरेणवः सिद्धिं दिशन्तु मे वाचां रसार्णव इवाम्भसाम्। राघवेन्द्रगुरोः पादपद्मपां सुलुठन्मनाः अप्पणाचार्यवर्योऽत्र सिद्धिं दिशतु कर्मणि। यः पूर्वं बोधयामास स्वप्ने मां विमुखं गुरोः 32 वर्षपर्यन्तं दुराचाररतं सदा प्रबोधितोऽप्यविश्वासात् अप्पणार्येण मूढधीः। नाकार्षं श्रीगुरौ भक्तिं पुनरासं कुकर्मणि। पुनः स्वप्ने समागत्य मन्त्रौ सव्यासकृष्णयोः अप्पणार्योऽहमित्युक्त्वा सेवाञ्चोपादिशद्गुरोः। अज्ञातश्रीगुरुस्तोत्रोऽप्येतत्प्रभृतिविश्वसन् गुरुस्तोत्रार्थमेवाहं पठन् गुरुमपूजयम्। एवं कतिपये काले निवृत्ते कोऽपि सद्यतिः स्वप्ने यदाह गोप्यत्वात् तद्वक्तुं न हि साम्प्रतम्। तदारभ्यावधूयाहं विषयान् बान्धवान् गृहं कोशं पित्रार्जितं पुत्रान् पत्नीद्वयमपि प्रियं मनसापि परित्यज्य गृहादन्यत्र तस्थिवान् उपास्य गुरुपादाब्जम् अवधूतस्ततोऽभवम्। लोके पित्रोर्यथा पुत्रे ततोऽपि प्रेमतोऽधिकात् मां रक्षति गुरुस्तस्मात् स पिताहं च तत्सुतः तत्राप्यनुसरन्ती मां द्वितीयाभूत् द्वितीयका गुरुराजानुमत्याहं स्वीचकारपतिव्रताम्। सुतं च जनयाञ्चक्रे तस्यां गुरुवत्यनुग्रहात् कुटुम्बजीवनं तत्राप्यासीत् तस्य प्रसादतः। पदे पदे समागत्य साक्षात् स्वप्ने ब्रवीति यत् गोप्यं वक्तुं न तद्युक्तं गुरुराजः कृपानिधिः। चोदितस्तेन वक्ष्यामि भक्तानुग्रहकाङ्क्षिणा श्रीराघवेन्द्रतन्त्राख्यं ग्रन्थं प्रत्यक्षसिद्धिदम्। धनस्य देवता विष्णुर्जामदग्न्योऽखिलेश्वरः सशङ्करशरीरस्थो यज्ञोच्छिष्टधनप्रदः इत्यादिगुरुवाक्येन धनदं पठनादिदं गङ्गादिसर्वतीर्थानां लभते स्नानजं फलं। वेदान्तभारतादीनां वेदानामपि साङ्गतः पठने यत्फलं तच्च सकृत्पठनतो भवेत्। सर्वमङ्गलमाङ्गल्यं सर्वतापप्रणाशनं सर्वरोगप्रशमनम् आयुर्वर्धनमुत्तमम्। स्त्रीहत्या बालघातश्च गोहत्या ब्रह्मशासनं सर्वहत्याकृतं पापं क्षयं यात्यस्य पाठतः। स्तेयी गुरुवङ्गनागामी तथा विश्वासघातकः अयोनिगामी यो मूढो ब्राह्मण्या सह सङ्गमी। कुयोनिमैथुनात् दुष्टो दुष्टो दुर्बुद्धिचेतसः नष्टस्वधर्मोऽप्येतस्य पठनात् शुद्धिमाप्नुयात्। विना पूजां विना ध्यानं विना न्यासं विना तपः विना जपं विना यज्ञं विना योगं च भावनां फलं तु लभते तेषां पठनाद्यस्य नित्यशः। अत्यन्तचित्तनैर्मल्यकरं दुःस्वप्ननाशनं योगानन्दकरं ज्ञानभक्तिवैराग्यदायकं भूतप्रेतपिशाचहननं
भूतप्रेतपिशाचोग्रब्रह्मराक्षसनाशनम् गन्धर्वमारीकूष्माण्डबालग्रहविनाशनम् स्वामिद्रोहपितृद्रोहपितृव्यद्रोहहारकम् वश्याकर्षणविद्वेषमारणोच्चाटनप्रदम् स्तम्भनं शत्रुवचसां प्रत्यर्थीकृतकर्मणाम् यन्त्रतन्त्रप्रशमनं चोरव्याघ्रभयापहम् राजबाधां क्षुद्रबाधां हरेत् कैवल्यदायकम् हृद्रोगं कुक्षिरोगं च शूलापस्मारगुल्मजम् एकाहिकं द्व्याहिकं च त्र्याहिकं चतुराहिकम् अनेकज्वरसम्बाधकुष्ठशोफक्षयादिकम् आधयो व्याधयः सर्वे प्रत्यङ्गिरपुरोगमाः एतस्य पाठमात्रेण पलायन्तेति दूरतः प्रतिवादिजयं विद्यां धनं राज्यं पशून् सुतान् कन्यां पत्नीं च लभते लोकपूज्यत्वमाप्नुयात् कृत्याभिचारगरलसर्वबन्धनिवारकम् प्रतिकूलवती भार्याप्यनुकूलवती भवेत् मातापितृसहृद्बन्धुनिन्दकः सर्वदूषकः अभक्ष्यभक्षको वापि मुच्यते पातकात् ततः एकावृत्त्या पठेदेतत् सर्वपापैः प्रमुच्यते सन्ततिं सम्पदं ज्ञानमारोग्यं चापि विन्दति द्विरावृत्त्या पठेद्यस्तु भक्त्या स स्याज्जगद्वशी त्रिरावृत्त्या पठेद्यस्तु त्रिमासं गुरुसन्निधौ लोकपूज्यत्वमाप्नोति राजाद्याः सेवका इव गुरोर्वारे च पुष्यार्को तन्महाराधनोत्सवे यः पठेत् शृणुयाद्वापि गुरुराजप्रसादतः इह भुक्त्वाखिलान् भोगान् गुरुभक्तिं च दुर्लभां ज्ञानं च हरिभक्तिं च तया मोक्षमवाप्नुयात् नारी श्रुत्वा तु सौभाग्यं सौशील्यं पतिवश्यतां चिरमाङ्गल्यमाप्नोति न सपत्नी कदाचन अप्पणार्यकृतं स्तोत्रं पठित्वादौ ततस्त्विदं पठेद्यदि फलं दद्यात् सद्य एव कलौ युगे कल्पतरुप्रभावः उद्धारकर्ता कलितागसोऽपि जियाच्चिरं विष्णुपराग्रगण्यः श्रीराघवेन्द्रो गुरुराडुदारः इति श्रीकृष्णावधूतपण्डितकृतौ श्रीराघवेन्द्रतन्त्रे प्रत्यक्षसिद्धिप्रदे पूर्वपीठिका नाम प्रथमपटलं समाप्तम् श्रीमध्वेशार्पणमस्तु।